क्षात् परब्रह्म तस्मै श्रीगुरवे नमः अखण्डमण्डलाकारम् येन चराचरम् तत्पदम् दर्शितम् येन तस्मै श्रीगुरवे नमः शुक्लाम्बरधरम् विष्णुम् शशिवर्णम् चतुर्भुजम् प्रसन्नवदनम् द्वाये सर्वविज्ञोपशान्तये वक्रतुण्डमहाकाया सूर्यकोटिसमप्रपा निर्विघ्नम् कुरु मे देव सर्वकार्येषु सर्वदा सरस्वतीगमस्तुभ्यम् वरदे कामरूपिणी विद्यारम्भम् करिष्यामि सिद्धे मे सदा ॐ नमः शिवाय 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 ॐ नमो नारायणाय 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 ॐ अच्युताय नमः ॐ अनन्ताय नमः ం గోవియ నమ శ్రీ హరి ఓం అచ్యుదయ నమ ఓం ఆనందయ ఓం గోవిందాయ నమ ఓం శ్రీ మహావిష్ణవే హరి ఓం అచ్యుదయ నమమ్ ఓం ఆనందయ న ఓం గోవిందాయ నమ ఓం శ్రీ హరి ఓం అచ్యుదయ నమమ్ ఓం అనండాయ నమ ॐ गोविन्दाय नमः ॐ श्री महाविष्णवे हरि ॐ अच्युदाय नमः ॐ आनन्दाय नमः ॐ गोविन्दाय नमः ॐ श्री महाविष्णवे हरि कृष्ण कृष्ण हरे कृष्ण सर्वज्ञदं सर्वज्ञमणविश्वेश विद्या मां शुप्रयत्न मे ओ तथा सवित्यमण्डलमध्यवर्ती नारायणा सरसि चासरसन्विष्टा केयूरवान् मकर कुण्डलवान् किरीडी हारीरन्मयवपुत्रः ॐ भोर्भुवत्स्वः तत्सवितोर्वरेण्यम् भर्गो देवस्य धीमहि यो ओम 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 ओ असोमा सगमया तमसो मज्योतिर्गमया मृत्योर्मा मृतंगम पूर्णमदर्णमित पूर्णा पूर्णमकच्छये पूर्णस्य पूर्णमाताया पूर्णमेवावशिष्यते ॐ शान्ति शान्ति शान्तिः